सप्तपञ्चाशं दशकं 57 प्रलम्बासुरवधः। रामसखः क्वापि दिने कामद भगवन् गतो भवान् विपिनं सूनोभिरपि गोपानां धेनुभिः अभिसंवृतो लसद्वेषः। सन्दर्शयन् बलाय स्वैरं वृन्दावनश्रियं विमलां काण्डीरैः सह बालैः भाण्डीरकम् आगमो वटन् क्रीडन् तावकनिधनस्पृहयालोः गोपमूर्तिरदयालुः दैत्यः प्रलम्बनामा प्रलम्बबाहुं भवन्तमापेदे। जानन्नप्यविजानन्निव तेन समं निबद्धसौहार्दः वटनिकटे पटुपशुपव्याबद्धं द्वन्द्वयुद्धमारब्धाः। गोपान् विभज्य तन्वन् सङ्घं बलभद्रकं भवत्कमपि त्वद्बलभीरं दैत्यं त्वद्बलगतम् अन्वमन्यथा भगवन्। कल्पितविजेतृवहने समरे परयूथगं स्वदयितत्तरं श्रीदामानम् अधदथाः पराजितो भक्तदास्तां प्रतयन्। एवं बहुषु विभूमन् बालेषु वहत्सु बाह्यमानेषु रामविजितः प्रलम्बो जहार तं दूरतो भवद्भीत्या। त्वद्दूरं गमयन्तं तं दृष्ट्वा हलिनिविहितगरिमभरे दैत्यस्वरूपमागात्य द्रूपात् स हि बलोऽपि चकितोऽभूत्। उच्चतया दैत्यतनोः त्वन्मुखमालोक्य दूरतो रामः विगतभयो दृढमुष्ट्या भृशदुष्टं सपदि पिष्टवानेनम्। हत्वा दानववीरं प्राप्तं बलमालिलिङ्घितं प्रेम्णा तावन्मिलतोर्युवयोः शिरसि कृता पुष्पवृष्टिरमरगणैः। आलम्भो भुवनानां प्रालम्बं निधनमेवम् आरचयन् कालं विहाय सद्यो लोलम्बरुचे हरे हरे क्लेशान्। ॐ श्री हरये नमः। सदा सर्वत्र गोविन्दनाम संकीर्तनं गोविन्दा गोविन्दा। नारायण अखिल गुरो भगवन् नमस्ते।